श्रीगुरुभ्यो नमः हरिः ओम् आगमार्थं तु देवानां रक्षतां कुरुघण्टारवन्नित्यं देवताः वानराञ्छनम् एष रक्षोहर श्रीमान्तरमातृविनाशनः अनेन घण्टामद्भर्तभारजेत्ताम्रोहरं देहो देवालय प्रोक्तो जीवो देव सदाशिवः विजयरज्ञारजन्माल्यं सोऽहं भावेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसति स्तम्भैश्चैवैषुभैः द्वारैश्चामररत्नाजगसिते शोभाभैमण्डितैः तत्रान्येनवचित्रसङ्गसमनैः प्रोद्भासिते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टवैरेष्टसोपानकैः नानारत्नविन्मदेशकलैरत्यन्द्रोभावकं माणिक्योज्ज्वलदीपदे प्रजते लक्ष्मीविलासात्रं ध्यायेर्मण्टपवर्तनैरुकलैः एवविधं सारकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीमा धात्रेर्मा दक्षिणद्वारे द्वारश्रीमा चन्दान्मा प्रदण्डान्मा पश्चिमद्वारे द्वारश्रीमा जजान्मा जजान्मा उत्तरद्वारे द्वारश्रीमः शङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेर गुरुपारम्भयक्रमेण स्वगुरुपादां पुनः यावत्तां प्रणौमि आसमन्द्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुदलञ्छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः प्रत्युत्वया धृता लोका देवित्वमुष्टुना धृता कुञ्जधारयमान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः अपसर्पन्दे भूता ये भूता भूमि संस्थिताः ये भूता विघ्नहर्तारस्तेषं दुर्वाचिना तीक्ष्णदमष्ट्रमहाकायाकल्पान्तधानोपमा भैरवाय नमस्तुभ्यमनुज्ञां धातुपरहसे अपक्रामन्दहोताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं शं रं लं यं अस्त्राय फट्। ओं गुरुभ्यो नमः गणपतये नमः दुर्गायै हीमाक्षं क्षेत्रबालान्वसं सरस्वतीमावं परमात्मने मा पठस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामि विनियोगः। ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यम्। ओम आपो ज्योतिरसोपदं ब्रह्मभूद्भुवस्वरों ओं नमो नारायणाय गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छंयोरावृणीमहे गातुं यज्ञाजा गातुं यज्ञमृजे दैवे स्वस्तिरस्नः ब्रह्मार्भेभ्यः ऊर्ध्वञ्जिगातुभेषितमिन्नोऽस्तुपदे षञ्चतुष्पदे ओं शान्ति शान्ति शान्तिः। आत्मशरीरशुद्धिरस्तु गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः ध्यानावाहनादि षोडशोपचारपूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षारितमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नृषी भव ठम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायद्महे पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चजन्यायद्महे पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चजन्यायद्महे पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्यस्त्र प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य सन्तोजं भ्रावितं केशवोपरि अङ्गलग्नं ऋष्याणां ब्रह्महत्यायुधं दहेत्। आत्मने नमः अन्तरात्मने परमात्मने नमः गन्धपुष्पाक्षत धूपदीपनैवेद्य नमस्कारात् गोपचारपूजा समर्पयामि। गोदीपदेवी रूपस्त्वं कर्म साक्षी विग्रहकृत यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्रा नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि। करिष्यमाण कर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपति प्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीरमुपमश्रवस्त्वं ज्येष्ठदातं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम्। ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। अवाहितमहागणाधीश्वराय नमः। ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनापूजां समर्पयामि। ध्यानम् आवाहनं पाद्यम् अर्घ्यम् आचमनीं स्नानं करिष्ये। स्नानं वस्त्रो धूपमाघ्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। धूरसि धूर्वन्तन्धोर्वजं वजन्धोर्वामः धूपमाघ्रापयामि। साध्यं त्रिवर्तसंयुक्तमन्दिनः योजितं मया ग्रहाणदेवेश त्रैलोक्यविलापः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छिन्नस्मिता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमेधि योजो न प्रौर्यादशमवृदे भव सत्यं त्वर्तेन परिषिञ्चामि। महागणपतये नमः। नैवेद्यार्थे इदं कदलीफलं महानैवेद्यं निवेदयामि तत्समर्थमस्तु।
अमृतोपस्नवसे स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा उपानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये अमृतपानीयं समर्पयामि महागणपतये नमः समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षरां समर्पयामि सकलाराधनैश्वर्तितमस्तु ओम क्षेत्रस्यादिविदं प्रार्थयेत् ओम क्षेत्रस्य पतिनामजगुं हितेने विरामसि कामश्वं दोषयत्नासरोवर्णादीर्षे क्षेत्रबालाय नमः वास्तोष्पदे प्रतिजानीह्यस्मान् स्वामेषो अनमेवो भवानः यत्त्वेव हे प्रतिदन्नो जुरस्वसन्न एतद्विपदे सन्दतस्पदे अमीवः वास्तोष्पदे विश्वारूपाण्याविशन् सखा आसुषेव एदिनः गणपतिक्षेत्रबाल वास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भः समवर्तराग्रे भूतस्य जातः प्रतिरेक आसीत् सदाधार पृथिवीं जामुते मां कस्मै देवाय हविषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि ओम सुमुखश्चैकनन्दश्चाकपिलो गजकर्णकः लम्बोदरश्चविकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशी तानि नामानि यः पठेषु विज्ञातवे विद्यारम्भे विवाहे प्रवेशे नृकमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे वा अश्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणाजने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे अद्य द्वितीयायां तिथौ वासरस्तु सौम्यवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वाकेनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः रवि नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य अम्बरीष नामधेयस्य मेषराशौ जातस्य विनीतगौड नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य श्रीशैल उल्कार नामधेयस्य वृश्चिकराशौ जातस्य श्रीनिवास नायक नामधेयस्य मकरराशौ जातस्य एस्ते नायक एस्ते राजेश नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य एस्एल रेड्डी नामधेयस्य कुम्भराशौ जातस्य कोमला नाम्न्याः पुनर्वसोनक्षत्रे मिथुनराशौ जातायाः शशिकिरण नामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य शरण्या नाम्न्याः श्रवणानक्षत्रे उत्तराषाढानक्षत्रे मकरराशौ जातायाः काव्या नागप्रसाद नामधेयस्य नक्षत्रे मिथुनराशौ जातस्य विनायक काम्बळे नामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य परशुराम नामधेयस्य मृगशिरानक्षत्रे मिथुनराशौ जातस्य मंजुनाथ नामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य रजनी नामधेयस्य तुलाराशौ जातस्य यशोदा नाम्न्याः ज्येष्ठानक्षत्रे जातायाः शिल्पा हरिहरभट्ट नामधेयस्य अनुराधानक्षत्रे जातस्य नलिना नाम्न्याः शुभनक्षत्रे शुभराशौ जातायाः सागर विठ्ठल कन्नूर नामधेयस्य कुम्भराशौ जातस्य रोहिणी नाम्न्याः स्वाति नक्षत्रे तुलाराशौ जातायाः यशवन्तकुमार नामधेयस्य वृश्चिकराशौ जातस्य धन्या नाम्न्याः पूर्वाषाढानक्षत्रे धनुराशौ जातायाः सुजाता नाम्न्याः स्वाति नक्षत्रे तुलाराशौ जातायाः कले अरसन् नामधेयस्य मिथुनराशौ जातस्य गिरिधर गोविंदय्य नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशौ जातस्य काव्यश्री नाम्न्याः स्वाति मृगशिरानक्षत्रे मिथुनराशौ जातस्य लक्ष्मी नाम्न्याः स्वाति नक्षत्रे तुलाराशौ जातस्य कल्लव्व कुम्भार नामधेयस्य शुभनक्षत्रे शुभराशौ जातस्य शरणम्मा कलारगि नामधेयस्य कृत्तिका नक्षत्रे मेषराशौ जातस्य विजय नामधेयस्य शतभिषा नक्षत्रे कुम्भराशौ जातस्य सर्वेषां सह कुटुम्बानां
क्षेमस्थैर्यवीरभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकामोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानाम् इह जन्मनि जन्मजन्मान्तरे वा बाल्यकौमारयौवनवार्धकेषु जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहवदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रप्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्यवरुस्तेजशूद्रप्रेष्यत्व अन्त्यहीनसख्यसुतत्यागदारविक्रयमातृद्रोह पितृद्रोह कुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषणक्षेत्रहरणादि आदताजित्वदोषपरिहारार्थं दत्तापहरणप्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन प्रदारापहरण मांसादिनिषिद्धभक्षणनिमित्तानां दारहस्त्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकर्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोगकृत्याचरित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनिततापत्रयनिवर्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रहपूर्णप्रसादसिद्ध्यर्थं बसवेश्वरसन्निधौ अतिरुद्रमहायाग महाप्रायश्चित्तमङ्गलशिवाराधनं च अक्षरकोटिजपयज्ञाराधनं कर्म करिष्ये निर्विघ्नेन परिमाप्त्यर्थं वेदोक्तगणपतिप्रार्थनं करिष्ये ओम भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्जरत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः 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 नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्फुरम्बोदराजीकरन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः महागणपतये नमः प्रार्थनां समर्पयामि ओम नमो हिरण्यवाहवे सेनान्ये दिशान्तवरते नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनामृते नमो नमः स्कन्दराज ऋषीपते पथीनामृते नमो नमः प्रजादिवज्ञादिनेन्द्रानामृते नमो नमः हरिकेशाजोपवीतिने पुष्टानामृते नमो नमः भवस्तेष्टीयतामृते नमो नमः रुद्राय प्रभाविने क्षेत्रानामृते नमो नमः सूताजाहञ्चाजवनानां पतये नमो नमो रोहिताय स्थभरजेक्षाणामृते नमो नमः मंत्रिणे पारिजातकक्षाणामृते नमो नमः भुवन्तजे पारिवस्कृतायोषधीनामृते नमो नमः श्रीघोषाय कृन्दते पत्तीनामृते नमो नमः स्तवीताय धामते सत्त्वनामपतये नमः नमः सहमानाय व्याधिन आव्याधिनीनामृते नमो नमः सुखभाय निषङ्गिणे स्तेनामृते नमो नमो निषङ्गिण ईशुधिमते तस्कराणामृते नमो नमः वंचते परिवंचते स्तादूनां नमो नमो निचेरवे परिचरायारण्यानामृते नमो नमः स्वचाभिभ्यो जिहागुं सभ्यो पुष्पदामृते नमो नमो सुमभ्यो नक्तञ्जरभ्यः प्रजन्तानामृते नमो नमः ईशुवद्भ्यो तन्माभिभ्यश्चमो नमो नमः आतन्तानेभ्यः प्रतिदधानेभ्यश्चमो नमो नमः आजच्छद्भ्यो विषयभ्यश्चमो नमो नमः आस्भ्यो विद्यभ्यश्चमो नमो नमः आसीनेभ्यश्च दानेभ्यश्चमो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च ओ नमो नमः सभाभ्यः सभापतिभ्यश्च ओ नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च ओ नमः नम आव्याधिनेभ्यो विविधेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगम्मतेभ्यश्च वो नमो नमः क्षेभ्यो क्षपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विरूपेभ्यश्च वो नमो नमः महाभ्याक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च
ओ नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च ओ नमो नमस्तक्षभ्यो रथकारेभ्यश्च ओ नमो नमः कुलालेभ्यश्च मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो दन्तकृभ्यश्च ओ नमो नमः मृगजुभ्यश्च वो नमो नमस्तभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च व्युक्तगैराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो पीठिष्टमाय च शुभदये च नमो ह्रस्वाय च वामनाय च नमो घृते च वृषीयुते च नमो वृद्धाय च संवर्धने च नमो अग्रजाय च प्रथमाय च नमः आश्वेतादिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च नमः च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठानिष्ठान नमः पूर्वराजताव्रताय नमो मध्यमाजतापगर्भाय नमो जगज्ञान बुद्धिजान नमः सोभ्यान प्रतिसर्यान नमो याम्यान क्षेम्यान नमः ओव्रज्ञान शल्याय नमः श्लोक्यान वसान्यान नमो ज्ञान कक्ष्यान नमः श्रवाय प्रतिश्रवाय नमः आधुरेनाय आधुरथाय नमः शूराय तावहिन्द्रे नमो ब्रह्मणे प्रोचने नमो बिल्बिने कवचने नमः श्रुताय श्रुतसेनाय नमो दुन्दुभ्यान दाहनन्यान नमो धृष्टवे च प्रभृषाय नमो दूताय च प्रहिताय नमो निषङ्गणे च कृते च नमस्ते समेताय धने च नमः स्वायुधाय च सुरन्दने च नमः स्तुत्याय च रथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वृत्याय च नमो वृषाय च नमो वेग्याय च विद्युत्याय च नमः एध्याय च दुप्याय च नमो वात्याय च रेस्त्याय च नमो वास्तव्याय च वास्तवाय च नमस्तोमाय च रुद्राय नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो उग्रेभ्याय च दूरेभ्याय च नमो हन्त्रेर्हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमः नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेर्थ्याय च पूर्याय च नमः पार्याय च भार्याय च नमः पुत्रणाय च रौत्रणाय च नमः आतार्याय च दातार्याय च नमः शुष्काय च भेन्याय च नमः सिगत्याय च प्रभाह्याय च नम इरण्याय प्रपथ्याय नमः किंशलाय दक्षिणाय नमः कपत्ने पुलस्तये नमो गोष्ठ्याय गृह्याय नमस्तल्प्याय गेह्याय नमः काट्याय कह्वरेष्ठाय नमो हृदयाय निवेष्ठ्याय नमः पाकं सव्याय रजस्याय नमः शुष्क्याय हरित्याय नमो लोप्याय लोलप्याय नमः ऊर्व्याय सूर्म्याय नमः पर्ण्याय वर्णशद्याय नमो बकुटमानाय भिघ्रते नमः आक्षिरते प्रक्षिरते नमो हिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विन्मुक्तेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम शांति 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 ओम सहस्राणि सहस्रदा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रार्भूम्यां तेषागुं सहस्रजोत्रेव धन्वारिन्मसि ओम भूर्भुवस्वरों साम्बसदाशिवरुद्रान् आवाह्यामि आवाहित साम्बसदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ओम नमो भगवते रुद्राय हरि ओम नमस्ते रुद्रमञ्जव उतोतशवे नमः नमस्ते अस्त्रहन्वने बाहुभ्यामृते नमः यात ईश शिवतमा शिवं भगवते धनुः शिवासरव्या जात उतजानो रुद्रमलया याते रुद्रशिवा तनोर्होरा पापकाशिनी सजानस्तनवासन्तमजागिरिषन्ताभिषाकषीः याभिषुङ्गिरिषन्तहस्तेर्वृषस्तवे शिवाङ्गिरित्रदाङ्कुर्माहिमाहिं सेः पुरुषं जगत् शिवेन उतसा त्वागिरिषाच्छावदामसि यथानस्त्रवमिज्जगरयक्ष्मकं सुमना असद अध्यभूतमुसि भक्ता प्रथमो दैव्योऽभिषग एकस्थिरवान्नभ्यं सर्वास्तजातुसान्यः अथो यस्ताम्रो अरुणवत भद्रसुमङ्गलः एते नागं रुद्राभिरो विक्षुषिरा सहस्रशो वैशाखं हेड इमहे अथो यो रथप्रमीलग्रीवो लोहितः तेन गोपा अदशन्नवसन्नहार्यः तेन विश्वाभूतार्थोप्रजातः नमो अस्तु नीलग्रीवाजः साक्षात् अथोदयस्रुत्वादोहन्तेभ्यो नमः प्रमुञ्चधन्वनस्वभुजोरार्तियोर्याम् आश्रयहस्त इदपःपराता भगवोप अवदत्तसहस्रकं सहस्राक्षरेषुधे शीर्यहल्यानां साक्षोरस्वराभः इत्यन्तरप्रवर्तरो बाणवाकुंसा अनेकं सेर्व आभुतस्य सङ्गतिः याते हेतर्मेषुष्टमहस्ते बभूवतेद्रोः यास्मान् विश्वतस्तुमलक्ष्मणापरिभुजा नमस्ते स्वादिभाजानादित्तवे उभाभ्यां तदेर्वो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्नान् मृणक्तो विश्वतः अथो य ईशुरित्तभारे अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय
श्रियंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। नमो हिन्द्यमाहवे सेनाम्जे पिशाञ्जवर्धे नमो नमः। वृक्षेभ्यो हरिकेशेभ्यो पशूनां नमो नमः। सत्सञ्जराय ऋषिपते पथीनां नमो नमः। प्रसादवत्याधिनेन्तानां पतये नमो नमः। हरिकेशायोपवितने पुष्टानां नमो नमः। भवत्हेत्ते जगतां नमो नमः। रुद्राजात्मवे क्षेत्राणां पतये नमो नमः। सूतायाहञ्चायवनानां पतये नमो नमः। रोहिताय स्थपरदेक्षाणां नमो नमः। मन्त्रिणे वाणिजातकक्षाणां नमो नमः। भवन्तदेवारिवस्त्रायोषधीनां पतये नमो नमः। उच्चैर्घोषाय क्रन्ददेवतीनां नमो नमः। कृष्णवीताय धावते सत्वनां पतये नमः। नमः सहमानाय व्याधनीनां नमो नमः। कुकुभाय निषङ्गिणे स्तेनानां नमो नमः। निषङ्गिण इषुधिपते पुष्कराणां नमो नमः। वञ्जते परिवञ्जते स्ताजूनां नमो नमः। निचेरवे परिचरायारण्यानां नमो नमः। श्रीकारिभ्यो ध्यागम्भ्यो भक्तां नमो नमः। सुमभ्यो नक्तञ्जरभ्यो प्रगन्धानां नमो नमः। पुष्टि इषिणे गिरिचराजकुलञ्चानां नमो नमः। इषुमभ्यो जन्माविभ्यश्च ओ नमो नमः। आनेभ्यः प्रतिदधानेभ्यश्च ओ नमो नमः। आदिच्छद्भ्यो विसृजद्भ्यश्च ओ नमो नमः। स्यद्भ्यो विद्युद्भ्यश्च ओ नमो नमः। आसीनेभ्यश्च दानेभ्यश्च ओ नमो नमः। सुभद्भ्यो जाग्रद्भ्यश्च ओ नमो नमः। तिष्ठद्भ्यो दावद्भ्यश्च ओ नमो नमः। सभाभ्यः स्वामिनिभ्यश्च ओ नमो नमः। अश्वेभ्यो अश्वपतिभ्यश्च ओ नमः। नमः व्याधिनेभ्यो विद्युन्देभ्यश्च वो नमो नमः। उगणाभ्यश्च गम्भीभ्यश्च वो नमो नमः। क्षयभ्यो निरुच्छपतिभ्यश्च वो नमो नमः। प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमः। गणेभ्यो गणपतिभ्यश्च वो नमो नमः। रूपेभ्यो स्वरूपेभ्यश्च वो नमो नमः। महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः। रथेभ्यो रथेभ्यश्च वो नमो नमः। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः। शत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमः। सख्यभ्यो रथकारेभ्यश्च वो नमो नमः। कुलानेभ्यः कर्माणेभ्यश्च वो नमो नमः। सञ्जिष्टेभ्यो विषादेभ्यश्च वो नमो नमः। ईशुकृभ्यो धन्मकृभ्यश्च वो नमो नमः। मृगजभ्यः शनिभ्यश्च वो नमो नमः। शुभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो। नीलग्रीवाय च शितिकण्ठाय च नमः। कवर्धिने च विक्षिप्तकेदाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। गिरिशाय च शिबिविष्टाय च नमो। भीषुष्टमाय च शुभये च नमो। ह्रस्वाय च वामनाय च नमो। बृहते च परिषीयसे च नमो। वृद्धाय च संवृद्धने च नमो। अग्र्याय च प्रथमाय च नमः। आशवेदाजिराय च नमः। शीघ्र्याय च शीभ्याय च नमः। ऊर्व्याय च वत्सल्याय च नमः। स्रोतस्याय च दीप्याय च नमो। ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वदाय च वरदाय च नमो। मध्यमाय च अपगर्भाय च नमो। निषद्याय च बुद्धिजाय च नमः। स्तोभ्याय च प्रतिहर्याय च नमो। याम्याय च क्षेम्याय च नमः। उरुपर्याय च खल्याय च नमः। श्लोक्याय च सावधान्याय च नमो। वन्याय च कक्ष्याय च नमः। श्रवाय च प्रतिश्रवाय च नमः। आधुरेणाय च दासरथाय च नमः। शूराय च विन्दते च नमो। वर्मिणे च वरूथिने च नमो। बिम्बिने च कवचने च नमः। श्रुताय च श्रुतसेनाय च नमो। दुन्दुभ्याय च हनन्याय च नमो। दुष्टवे च प्रमृषाय च नमो। दूताय च प्रहिताय च नमो। निषङ्गणे च श्रीमते च नमस्तीक्ष्णे च वेदाग्ने च नमः। स्वायुधाय च सुदन्वने च नमः। स्तुत्याय च वत्थ्याय च नमः। काट्याय च नीप्याय च नमः। सूर्याय च सरस्याय च नमो। आद्याय च वैशन्ताय च नमः। कूप्याय च नावत्याय च नमो। ऋषाय च वृष्याय च नमो। मेघ्याय च विद्युत्याय च नमः। एद्रिजाय च तापत्याय च नमो। वात्याय च रेष्म्याय च नमो। वास्तव्याय च नमः। स्तुवाय च नमः। स्तोमाय च रुद्राय च नमः। ताम्राय च दारुणाय च नमः। शङ्गाय च पशुपतये च नमः। उग्राय च भीमाय च नमो। अग्रे वधाय च दूरे वधाय च नमो। हन्त्रे च हनीयसे च नमो। वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः। शम्भवे च भजोभवे च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च नमः। तीर्थ्याय च कूल्याय च नमः। पार्याय च आर्याय च नमः। प्रतरणाय च तोत्रणाय च नमः। आचार्याय च आद्याय च नमः। शिष्याय च हेन्याय च नमः। सिकत्याय च प्रवाह्याय च नाम एरण्याय च प्रवत्याय च नमः। किंशदाय दक्षिणाय च नमः। कवर्तने च पुरस्पदे नमो। गोष्ठ्याय च गह्याय च नमः। स्तुत्याय च गेह्याय च नमः। कात्याय च गह्वरेष्ठाय च नमो। हृदयाय च निवेष्ठ्याय च नमः। पागं हृद्याय च रजस्याय च नमः। शुक्याय च हर्त्याय च नमो। लोक्याय च लोलप्याय च नमः। ऊर्व्याय च सौम्याय च नमः। वर्ण्याय च वर्णहत्याय च नमो। भगवानाय च विघ्नते च नमः। आखिलते च प्रखिलते च नमो। किरिकेभ्यो देवान् आगं हृदयेभ्यो नमो। क्षीणकेभ्यो नमो। सिंहकेभ्यो नमः। आनिर्हतेभ्यो नमः। आमीवत्तेभ्यः द्रापे अन्धस्वरे दरिद्रन्नीलोहिता
येषां पुरुषाणाम् येषां पशूनाम् आभेर्मा रोमो येषां किञ्चनामपद याते रुद्रजिमातनो शिवा विश्वाहवेशति शिवा रुद्रस्तवेशति रजामवजीवसे इमागुं रुद्राय तमसेकवर्तने अक्षरद्वैराज प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विष्णुं पुष्टङ्ग्रामे स्पन्दनातुरं मृडानो रुद्रोदनो मेऽस्कक्षरद्वैराज नमसा विधेमते यच्छन्दजोष्टमरुराजदेवता तदस्यामतमरुद्रप्रणीतौ मानो महान्तपतमानो भगं मानोक्षन्तपतमानोक्षितं मानोपधेः पितरम्बोतमातरं प्रजामानस्तवोरुद्ररीरिषः मानस्तोकेतरते मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः ीरान्मानोर्प्रभावितो वधेन विष्णुन्तोर्मसा विधेमते आरात्ते गोघ्नपूर्विघ्ने क्षरद्वीराय सुन्दपस्मेते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नश्चिरं यच्छद्विगणः आह स्वहि श्रुतङ्गर्तसंयुवानं मृगन्नभीमपहत्तमुग्रं मृडाय रुद्रे रुद्रस्तमानो अन्यन्ते स्तन्निवन्तु सेनाः हरिणो रुद्रस्य हेतुर्विनक्वरित्रेषस्वर्मदृहायोः अवस्थिरा भगवद्भक्तनुष्वमीड्यस्तोकाय तनजाय नीढुष्टमशिवतमशिवो न स्मना भव परमे वृक्षायुधं धिराजगत्ब्रह्मसार आतुरविनाकं विभ्रदागहि विकिरीटविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतुजोऽन्यमस्तन्निवन्ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतजः तासामीशानो भगवत्पराचीरामसाकृते सहस्राणि सहस्रशोजेर्द्राणि भूम्यां शेषागुं सहस्रजोदने वसन्त्वार्पसे नमो रुद्रेभ्यो जय पृथिव्याञ्जे अस्मिन् महच्चरणवे अन्तरिक्षे भवाधि नीलग्रीवाश्रीकण्ठा शर्वाधाक्षमात्राः नीलग्रीवाश्रीकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु नीलग्रीवाविलोहिताः ये भूता रामधिवरजोऽभिषेकाः सक्कवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु प्रोजनान् ये पथां प्रतिरक्षित ऐलपदाजितः ये तीर्थानि प्रतरन्ति सगावन्तो ऋषङ्गिणः एतावन्तश्च भूयागंसश्च दिशो रुद्राविदस्थिरे तेषागं सहस्रजोदने वसन्त्वार्मसि नमो रुद्रेभ्यो जय पृथिव्याञ्जे अन्तरिक्षे जय दिविजय सावन्तं वातो वर्षविषदस्तेभ्यो दशप्राचेर्दशदक्षिणादशप्रीचेर्दशोदीचेर्दशोर्द्वास्तेभ्यो नमस्ते नो विलयन्तु तेजं विष्णोजस्तनोद्वयस्थितं भोजम्भेर्धामि हर नमः पार्वतीपदे हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतात् एते सहस्रमयुतं पाशामृत्यो मृत्याजहन्तवे तान् यज्ञस्वाजिना सर्वान् यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि इवं वस्त्राणि पीवसावसाथे जपोर्चित्रां नमोऽग्राः अवादिरथप्रधान विश्वारुतेर्मित्रावृणाशेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यच्छारं पुरस्तात् आयुष्यमग्रं मदमञ्चशुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान् दुराधृणान् नित्यपुष्टाङ्गीषीम् ईश्वरीकं सर्वभूतानान्तामिहोपक्रियश्रियं गन्धान् धारयामि अर्चित प्रार्चित प्रियमेधासो अर्चिता अर्चन्तपत्रिका उदवर्णधिष्ठर्चिता अक्षतां समर्पयामि आजनेत प्रागदूर्वारोहं कृष्णे कदाश्च पुण्डरीकाणिपुत्रस्य ग्रहा इमे पुष्पाणि च समर्पयामि नवपूजां करिष्ये ॐ वामायीर्मा ज्येष्ठायीर्मा रौद्रीर्मा कालीर्मा कलविकलनीर्मः बलविकलनीर्मः बलप्रमथन्नीर्मः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्यामि वाहव्याशं मूर्त्यामावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहर सपरिवार सर्वालङ्कारभूषित श्री साम्बदाशरुद्रार्मः ॐ भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्तापितो भव सन्निहितो भव निरुद्धो भव अवगन्धितो भव अमृतीकरणो भव व्याप्तो भवत्प्रन्नवरतो भवाक्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदवर्गमिदवर्घ्यं वामदेव ऋषिवं कृष्णः दाशवर्त्रो देवता बिभ्रद्दोर्भिकुठारं मृगभजवरो स्पृहन्नो महेशः नानालङ्कारदीप्तं सरसिजनिलयो व्याघ्रजन्मात्तमासाः ध्येयो मुक्तापरागान्तरसगलिता विप्रमस्तन्तवक्त्रः लक्षकोटिरकोटिघटितरुद्रः लं पृथिव्यात्रे भगवन्त्यामि आकाशात्रे समर्पयामि वायुवात्रे महाधूपमर्पयामि नमोदात्रे नैवेद्यमुपयामि धूमात्रे ताम्बूलं समर्पयामि गन्धार्जोपहारमुखराराधनैस्तत्सास्तु द्वादशपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः ऋषभध्वजाय नमः शिवासने नमः
रामाङ्गनाथनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः पराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि समर्पयामि अवाहनं भक्तिं धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रैलोक्यं ज्योतिषं मया दीपं ग्रहाण देवेश त्रैलोक्यतिभिरापः दीपं दर्शयामि निवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृती भवा सत्यं त्वर्तेन परिषिञ्चामि महागणाधीश्वरामश्री अमृतदाशरुद्रार्वः नैवेद्यार्थिरं नाളികേരखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमस्तु अमृतोपश्रमसै स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा धाराय स्वाहा स्वानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिर्ह्यतां मध्यमप्रमाणिं समर्पयामि साम्बदाशरुद्रार्वः महागणाधीश्वरार्वः समर्पिता नाളികേരखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिक पुण्यफल प्राप्त्यर्थे वेदोक्त कर्पूर मंगल नीराजने विनियोगः ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः सर्वविघ्नाय नमो बलविघ्नाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो ब्रह्मणाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वरूपेभ्यः मंगल नीराजदीपं दर्शयामि रक्षान्धारयामि ओम गणानां त्वा गणपतिगुं भवामहे कविं कवीनां वनश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रृण्वन्नोतिभिस्सीदसादरं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादोऽस्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतले तस्यायः परः स महेश्वरः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सम्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापात्मा पापं त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासते नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजाप्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजाप्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यादनामुक्त्या पूजायज्ञक्रियादिषु दूरं सम्पूर्णाञ्जाति सद्यो वन्दे तमच्युताम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणा हस्ताभ्यां बद्ध्यावतरेण शक्त्या यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि
अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयताम् तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं वरम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वरा ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थामदानिषगं सृषद्विश्वे देवाः सूक्तवाचः पृथिवीमा धर्मामाहिकं सेर्मधुपनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदीन् देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोर्वदन्तु ॐ शान्तिः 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 हरिः ॐ